श्रीब्रह्माकृतं श्रीगणेशस्तोत्रम् श्रीगणेशाय नमः। ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः। सर्वदेवाग्रपूज्योऽयं शेषे त्वञ्च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः। सर्वदेवगणस्याय मधिपो भून्महाभुजः। भवतोऽपि गणायेतो तेषामप्यधिपो भव। तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः। नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं येयुः। विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम् तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः। गणेशे पूजिते देवाः पूजिता कार्यसाधका। ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः। सर्वदेवाग्रपूज्योऽयं शेषे त्वञ्च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः। सर्वदेवगणस्याय मधिपो भून्महाभुजः। भवतोऽपि गणायेतो तेषामप्यधिपो भव। तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः। नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं येयुः। विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम् तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः। गणेशे पूजिते देवाः पूजिता कार्यसाधका। ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः। सर्वदेवाग्रपूज्योऽयं शेषे त्वञ्च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः। सर्वदेवगणस्याय मधिपो भून्महाभुजः। भवतोऽपि गणायेतो तेषामप्यधिपो भव। तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः। नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं येयुः। विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम् तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः। गणेशे पूजिते देवाः पूजिता कार्यसाधका। ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः। सर्वदेवाग्रपूज्योऽयं शेषे त्वञ्च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः। सर्वदेवगणस्याय मधिपो भून्महाभुजः। भवतोऽपि गणायेतो तेषामप्यधिपो भव। तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः। नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं येयुः। विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम् तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम्।
सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतु तेषामप्यधिपो भव तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भुतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्नाभयं येयुः विघ्नेशोऽयमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतु तेषामप्यधिपो भव तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भुतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्नाभयं येयुः विघ्नेशोऽयमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतु तेषामप्यधिपो भव तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भुतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्नाभयं येयुः विघ्नेशोऽयमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतु तेषामप्यधिपो भव तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भुतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्नाभयं येयुः विघ्नेशोऽयमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम्
सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतो तेषामप्यधिपो भव तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्नाभयं येयुः विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम् तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतो तेषामप्यधिपो भव तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्नाभयं येयुः विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम् तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतो तेषामप्यधिपो भव तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्नाभयं येयुः विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम् तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतो तेषामप्यधिपो भव तस्माद्गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्नाभयं येयुः विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम्
तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वञ्च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतो तेषामप्यधिपो भव तस्माद् गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्ना भयं येयुः विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम् तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका ब्रह्मोवाच शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्रपूज्योऽयं शेषे त्वञ्च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेवगणस्यायमधिपो भून्महाभुजः भवतोऽपि गणायेतो तेषामप्यधिपो भव तस्माद् गणाधिपोस्त्वेष गजास्य त्वाद्गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरो यतः नन्दे चाद्भूतकर्मासौ ददौ तेनैकदन्तकः हेरम्ब इति नामास्य बीजरूपं सदास्तु लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्ना भयं येयुः विघ्नेशो यमतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपम् तस्य यात्राफलं सिद्ध्येदारब्धास्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवाः पूजिता कार्यसाधका